रामस्तुति। अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणामलङ्कारं वैदेहीनामलङ्क्रियां रघूनां कुलदीपं च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवां पुत्रं दशरथसाद्यां पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं सदानन्दमतानुकां कौसल्यागर्भसम्भूतं वेदिगर्भोदितं स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्दीवरेक्षणां चन्द्रकान्ताननाम्भोजं चन्द्रबिम्बोमाननं मत्तमादङ्गगमनं मत्तं सौतूकतां चन्दनार्तभुजामत्यं कुङ्कुमात्रकुचस्थलिं चापालङ्कृतहस्ताब्जं पद्मालङ्कृतपाणिकां चरणागतगोप्तारं प्राणिमातृप्सादिकां कालमेघनिपं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यसृक्वस्त्रभूषणम् अनुक्षणं कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्येन सहसाकारौ त्रैलोक्यगृहदम्पती इमो युवां प्रणम्याहं भजामत्यकृतार्थताम् अनेकस्तौत्यस्तुत्यं रामं सीतां च भक्तितः तस्य तौ धनुतः पुण्य सम्पदां सकलार्थितः एवं श्रीरामचन्द्रस्य जानक्यास्य विशेषतां कृतं हनुमता पुण्यं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नुयात् विजयं चाप्नुयात् धृतम्।